नमस्कार अहम् गोपाल प्रसाद शर्मा श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वेद विभागे सहायकाचार्य अस्म सर्व अस्याम ई पी जी पाठशालायां स्वागत अस्य पाठ्यांशस्य से नाम विश्वामित्र नदी संवाद सुकतम्। ऋग्वेदस्य तृतीय मंडले इदम् संवाद सुकतम् अस्ति। अत्र अस्मिन् संवाद सुक्ते विश्वामित्रः ऋषि चतुर्थी षष्ठी अष्टमी अष्टमीदशमीनां ऋचां नद्यः ऋषिकाः अत्र अन्तिममन्त्रस्य अनुष्टुप्छन्दः शेषाणां तिष्टुप्छन्दः यद्यपि षष्ठे सप्तमे च मन्त्रे विश्वामित्रः नद्यश्च स्तूयन्ते तथापि सम्पूर्णे सूक्ते इन्द्र एव देवता पुरा विश्वामित्रः पैजवनस्य सुदासोराज्ञः पुरोहितो बभूव स च पौरोहित्येन लब्धधनः सर्वं धनम् आदाय विपाटश्रुतद्र्योः सम्भेदम् आययौ अनुययुः इतरे अथ उत्थितीर्षुः विश्वामित्रः अगाधजले ते नद्यौ दृष्ट्वा उत्तरणार्थं आद्याभ तुष्टा वथमंत्र पाठ प्रपर्वताशती उपस्था दशवे इव विशिते हासम गावशुभ्रे विपाट विपाटच्छुतु पयसा जवेती प्रथम मंत्र पदपाठता उशती उपस्थात अश्वे इवे इव विसिते इति वि सिते हासमाने इति गावा इव शुभ्रे इति मातरा रिहाणे इति शुतुद्रि पयसा जवेते इति प्रथममन्त्रस्य अन्वयः विशिते हासमाने अश्वे इव रिहाणे शुभ्रे मातरा गावेव शुतुद्रि पर्वतानाम् उपस्थात् उशति पयसा प्रजवेते प्रथम मन्त्रस्य भावार्थं मन्दुरातः उन्मुक्ते अन्योन्यम बलेना स्पर्धमाने बडवे इव प्रलेढुं इच्छन्त्यौ शोभने कल्याण्यौ श्वेतवर्णेवा मातरौ गावौ इव विपाट शुतुद्र्यौ शैलानां उपस्थानात् निर्गत्यं समुद्रम उषत्त्यौ कामयमाने उदकेन संयुक्ते प्रकृष्टेन वेगेन गच्छतः द्वितीयमन्त्रस्य पाठः इन्द्रेशिते प्रसवं भिक्षमाणे अच्छा समुद्रं रथ्येव याथः समाराणे ऊर्मिभिः पिन्वमाने अन्या वा वामन्या मप्येति शुभ्रे द्वितीयमन्त्रस्य पदपाठः इन्द्रेषिते इतीन्द्र इषिते प्रसवं भिक्षमाणे इति अच्छ समुद्रं रथ्या इव याथः समाराणे इति सम आराणे ऊर्मि पिन्वमाने इति अन्या वाम अन्याम अपि एति शुभ्रे इति द्वितीय मंत्रस्य अन्वयः इंद्रेशिते समाराणे ऊर्मि पिन्वमाने प्रसवं भिक्षमाने शुभ्रे रथेव समुद्रम अच्छो याथा वाम अन्या अन्याम अपि एति द्वितीय मंत्रस्य भावार्थः हे नद्यौ इंद्रेण प्रेषिते युवा संगच्छमाने तरंग परिसर प्रदेश संतर्पयन्त्यौ अनुज्ञां भिक्षमाने प्रार्थयमाने शोभमाने रथमार्गेण रथम इव युवा समुद्रम आभिमुख्येन गच्छतः युवयोः मध्ये अन्या एका अन्याम् अपराम् नदीम् अपि गच्छति परस्परम् ऐक्यम् आपद्यते इत्यर्थः तृतीयमन्त्रस्य पाठः सिन्धुं अच्छासिन्धुं मातृतमामयासं विपाशमुर्वीं सुभगामगन्म वत्समिव संरिहाणे समानं योनि मनुसञ्चरन्ति तृतीयमन्त्रस्य पदपाठः अच्छ सिन्धुं मातृतमाम् अयासं वि पाशम् उर्वीं तु भगाम् अगन्म वत्सम् इव मातरा संरिहाणे इति संरिहाणे समानं योनिम् अनु सञ्चरन्ती इति संचरन्ती तृतीयमन्त्रस्य अन्वयः मातरा वत्सं रिहाणे इव समानं योनिम् अनुसञ्चरन्ती मातृतमां सिन्धुम् अच्छ अयासं उर्वीं सुभगां विपाशम् अगन्म तृतीयमन्त्रस्य भावार्थः हे नद्यौ मातरौ धेनु धेनू वत्संलिहाने इव जिह्वया लेढुमिच्छन्त्यौ यथा वत्समनुगच्छतः तद्वत् एकं स्थानं समुद्रं लक्षीकृत्य सम्यक् चरन्त्यौ अतिशयेन मातृस्थानीयं समुद्रं युवाम् अयाशिषं विस्तीर्णां कल्याणीं विपाशं त्वामगन्म वयं प्राप्ताः स्मः भूमिं विपाटयति तस्माद् विपाट् उच्यते इति निरुक्ते चतुर्थमन्त्रस्य पाठः एना वयं पयसा पिन्वमाना अनुयोनिन्देवकृतं चरन्तीः नवर्तवे प्रसवः सर्गतक्तः किंयुर्विप्रो नद्यो जोहवीति चतुर्थमन्त्रस्य पदपाठः एना वयं पयसा पिन्वमानाः अनु योनिं देवकृतं चरन्तीः न वर्तवे सर्ग सर्गतक्तः किं युः विप्रः नद्यः जुहवीति चतुर्थमन्त्रस्य अन्वयः वयम् एना पयसा पिन्वमानाः देवकृतं योनिम् अनुचरन्तीः प्रसवः न वर्तवे विप्रः नद्यः किं युः जुहवीति चतुर्थ मंत्रस्य भावार्थ एवम स्तुते नद्यौ विश्वामित्रं प्रत्युचतु वयम् अनेनैव उदकेन क्षरन्त्यो देवे नेन्द्रेण संदिष्टं स्थानं समुद्रं अनुचरन्त्यो भवाम अस्माक मिन्द्रकृतः प्रसक्तगमनः न निवर्तयितुं शक्यः एवम सति अयम् ब्राह्मणः किमिच्छन् असमान नदीहि आभयति अस्मिन् मन्त्रे द्वयोहो बहुवचनं पूजार्थम् पञ्चम मन्त्रस्य पाठः रमध्वं मे वचसे सोम्याय ऋतावरी रूपमुहूर्तमेवहि प्रसिन्धुमच्छ ब्रहती मनीषा वस्युरभ्हे कृषिकस्य सूनुः पञ्चम मन्त्रस्य पदपाठः रमध्वं मे वचसे सोम्याय ऋतावरीहि उपमुहूर्तम् सिंधुम अच्छ बृहति मनीषा अवस्यु अभ्वे कुशिक सूनु पंचमंत्रवय अवस्यु कुशिकस्य सूनु बृहति मनीषा सिंधुम अच्छ प्र अभे ऋताव मे सौम्याय वचसे मुहूर्त भावार्थः आत्मनः भावा आत्मन अवन रक्षण इच्छन् राजर्षे कुशिक पुत्र अहम विश्वाम बृहत्या महत्या मनीषया स्तुत्या प्रज्ञया वुतुद्रीम आभिमुखन प्रकर्षेण आह्वयामी हे ऋतावरी ऋत मित्युदकनाम हे उदकवत्यः मम विश्वामित्रस्य सोमसम्पादिने वचसे अत्र पञ्चम्यर्थे तृतीया अयनैः एभिः अतिप्रवृद्धैः उदकैः अवनैर्वा कामैः एतैः अस्मत् प्रार्थनाविशेषैः उत्तरेम गृहान् गच्छेम वित्तं प्रापयेम इत्येवमादिभिः निमित्त प्राथ्यमस्म मुहूर्तमात्र क्षणमात्र उपरता भवतो, मंदवेगा मंदगात यद अहम षठ मंत्र पाठ इंद्रो अस्व देवो नगत सविता नयत तस्य वयम् प्रसवे याम उर्वे ष्ठमंत्र पदपाठ इंद्रस्म वज्र वज्रबा अप अहन् वृत्रम परिधिम् नदीना देव अनयत सविता सुपाणि त उर्वीहि याम उर्वी षमंत्र वज्रबाइ इंद्र अस्मा अरदत नदीना पिधि वृत्रम अपअन सविता सुपाणी देव अनयत उर्वी याम उर्वीयाम षमंत्र भावा नद्य प्रोचु हे विश्वाम वज्रम बलवान् सज्रहु अस्मान् अखनत कथं अखनत इति प्रश्ने सति उच्चते शब्दकारिणीनाम नदीनाम परितो वर्तमानम् उदकम् मेघम् अपहतवान सर्वस्य जगतः प्रेरकः सर्वार्थप्रसवितावा सविता शोभनवूपानी हस्तोयस्य सह कल्यानपानी वा दिवतमानः इंद्रो मेघभेदनम् कृतवा वर्षत्वारेण समुद्र. मगमयत् यत एवं सः अस्माकं खनिता नेता चातो वयं नद्यः तादृशसामर्थ्योपेतस्य इन्द्रस्य प्रेरणे आदेशे ऊर्णुवत्यः गच्छामः सप्तममन्त्रस्य पाठः प्रवाच्यं शश्वधा वीर्यं तदिन्द्रस्य कर्म यदहिं विवृश्चत विवज्रेण परिषदो जघानायन्नापोयनमिच्छमानाः सप्तममन्त्रस्य पदपाठः प्रवाच्यं शश्वधा वीर्यं तत इन्द्रस्य कर्म यत् अहिं विवृश्चत वी वी परि परिसदः जघान आयन् आपः अयनम् इच्छमानाः सप्तममन्त्रस्य अन्वयः यत अहिम विवृश्चत इन्द्रस्य तत कर्म वीर्यं शश्वधा प्रवाच्यं वज्रेण परिसदः वि जघान आपह अयनम् इच्छमानाः आयन सप्तममन्त्रस्य भावार्थः यः अयम् इन्द्रः मेघम् उदकप्रेरणार्थं जघानेति यत कर्मच्छेदनरूपं तदिदं तस्य इन्द्रस्य सामर्थ्यं सर्वथा प्रकर्षेण वचनीयं वज्रेण स्वायुधेन परितः सीदतः आसीनान् प्रतिबन्धकारिणः असुरान् विजघान् अथ आपः स्थानं समुद्रम् इच्छमानाः आगच्छन् अष्टममन्त्रस्य पाठः एतद्वचो जरितर्मापि मृष्ठा आयत्ते घोषानोत्तरायुगानि उक्थेषु कारो प्रतिनोजुषस्व जुशस्व, मानो, निकह, पुरुषत्रा नमस्ते अष्टममन्त्रस्य पदपाठः एतत् वचः जरितः मा अपि मृष्ठाः आ यत ते घोषान् उत तरा युगानि उक्थेषु कारो इति प्रति नहा जुषस्व मा नः निकरितिकः पुरुषत्रा नमः ते अष्टममन्त्रस्य अन्वयः जरितः ते एतत् वचः मा अपि मृष्ठाः यत उत्तरा युगानि घोषान् कारो उक्थेशु, नहा प्रति जुशस्व पुरुषत्रा नहा मा नि कह ते नमः अष्टममन्त्रस्य भावार्थः नद्यः प्रसङ्गाद् इन्द्रं स्तुत्वा विश्वामित्रं प्रत्योचुः हे स्तोतः त्वदीयं संवादात्मकं वचो मा विस्मार्षीः त्वदीयमिदं वचः उत्तरेषु याज्ञिकेषु युगेशु मनुष्यः आघोषयष्यन्ति हे शस्त्राणां कर्तः यज्ञेषु त्वं नह अस्मान् प्रतिसेवस्व भाजय संवादआत्मकेन तेन वाक्येन प्रतिसेवस्व इदानीं पुरुषेषु अस्मान् उक्ति प्रत्युक्ति रूप संवादवाक्याध्यापनेन नितरां पुंवत प्रागलभ्यं मा कार्षीः तुभ्यं नमः नवममन्त्रस्य पाठः ओषुस्वसारः कारवेष्णोत ययौ वो दूरादनसारथेन निषू नमध्वं भवतासुपारा अधो अक्षाः सिन्धवः श्रोत्याभिः नवममन्त्रस्य पदपाठः ओ इति स्वसारः कारवे शृणोत ययौ वहा रथेन। नी नि सुनमध्वं भवत सु पाराः अधः अक्षः सिन्धवः श्रोत्याभिः नवममन्त्रस्य अन्वयः स्वसारः सिन्धवः सुष्णोत वह दूरात् अनसारथेन ययौ कारवे श्रोत्याभिः सुनी नमध्वं सुपाराः भवत अधो अक्षाः नवममन्त्रस्य भावार्थः अधुना विश्वामित्रो वदति हे भगिन्यः सिन्धवः हे नद्यः अस्मदीयं वचनं सुष्ठु ओष्णोत ओ इति प्रगृह्य संगकम युष्मान् विप्रकृष्ट देशात् अनोभिश्च रथैश्च प्राप्तः अस्मि स्तोत्रं कुरवाणम् मदर्थम् श्रवणशीलाभिः अदभिः यूयं सुष्ठु आत्मना स्वयं प्रभा भवतः स्वल्पाह भवतः मम सुखेन पारयितव्या भवतः अक्षस्य अधोभूताः भवत रथाङ्गस्य अक्षस्य अधस्तात् भवत यदा आपः अक्षस्य अधस्ताद् भवन्ति तदा रथादीनि नेतुं शक्यन्ते तस्मात् तत्परिमाणोदकाः भवत इत्याशयः दशममन्त्रस्य पाठः आते कारो शृणवामावचांसि ययाथ दूरा निते नितेनंसै पीप्यानेव योषा मर्यायेव कन्या शश्वचै ते दशममन्त्रस्य पदपाठः आ ते कारो इति शृणवाम वचांसि ययाथ दूरात रथेन नि ते नंसै पीप्याना इव योषा मर्याय इव कन्या शश्वचै त इति ते दशममन्त्रस्य अन्वयः कारो ते वचांसि आशृणवाम दूरात् अनसा रथेन ययाथ ते पीप्यानेव योषा कन्या मर्यायेव शश्वचै ते नी दशम दशममन्त्रस्य भावार्थः हे स्तुतिकर्तः स्तोमानां कर्तः स्तुतिविशेष एव स्तोम उच्यते तव उक्तपूर्वाणि वाक्यानि वयम् आभिमुख्येन कारत्स्न्येन वा शृणवाम तव समीहितं करवाम यतस्त्वं दूरादागतः असि परिश्रान्तः तस्मात् त्वयि नः कारुण्यम् अतः आदरवत्यो ब्रूमः अनसा शकटेन रथेन च याहि वयं च त्वदर्थं यथा स्त्री माता पाययमाना पुत्रं स्तनं पाययन्ति निनमेत प्रभी भवेत एवं भवामः एवमुक्त्वा पुत्रोपमया कदाचित् अयं क्रोधमियाद इति मनवाना सत्य नद्य पितृकन्यासंबद्धा अन्या उपमा उपादिरे यथा कुमारी शिशु मनुष्याय पित्रे भ्रात्रे वा परिश्वजनाय नम्रा भवति तदवत तदर्थ प्रभ्वी भवाम ते इत्यस्य पुनरुक्ति ही आदरार्था एकादशस्य मन्त्रस्य पाठः यदङ्गत्वा भरता भरतास्सन्तरेयुर्गव्यन् ग्राम इषित इन्द्रजूतः अर्षादः सर्गतक्तो आवो वृणे सुमतिं यज्ञियानाम् एकादशस्य मन्त्रस्य पदपाठः यत् अङ्गत्वा भरताः तरेयुः गव्यन् ग्रामः इषितः इन्द्रजूतः अर्षात् सर्ग, सर्गतक्तः आ वह, वृणे सुमतिम, यज्ञियानाम् एकादशस्य मन्त्रस्य अन्वयः अङ्ग यत भरताः त्वा सन्तरेयुः गव्यन् इषितः इन्द्रजूतः ग्राम अर्षा सर्गतक्त प्रसव अह यीयाना वह सुमति आवृणे मंत्रस्य मंत्र विश्वाम नदी प्रत्युवाच हे अंग मंत्रणे हे नद्यः यदा क्षिप्रम सर्वे मदीयापरमेकता

अज्ञा अहं तो यहां युष्माकोभनबुद्धि सर्वत संभे द्वादश्य मंत्र पाठ अताषुर्भरतागव्यवह सदीना प्रिंवध्विषयती सुराधा आवक्षणा प्रणध्व यात शीभम द्वादश मंत्र पदपाठ अतारिशुः भरताः गव्यवः सम् अभक्त विप्रः सुमतिं नदीनां प्रपिन्वध्वं इषयन्तीः सुराधाः वक्षणाः पृणध्वं यात शीभं द्वादशस्य मन्त्रस्य अन्वयः गव्यवः भरताः अतारिषुः विप्रः नदीनां सुमतिं सम् अभक्त इषयन्तीः सुराधाः वक्षणाः प्रपिन्वध्वम् आ प्रिणध्वं शीभं यात द्वादशस्य मन्त्रस्य भावार्थः सर्वे यज्ञेन गाः इच्छन्तो भरतवंशजाः तां नदीं समतरन् मेधावी विश्वामित्रो नदीनां शोभनां स्तुतिं समभजत यूयन्तु यथापूर्वं मनुष्याणाम् अन्नम् उत्पादयितुमिच्छन्त्यः कुल्यादिद्वारा अन्नं कुर्वाणाः वा अत एव शोभनधनाः वक्षणाः कृत्रिमसरितः कुल्याः प्रपिन्वध्वं प्रकर्षेण तर्पयत कूलानि च आपूरयत कूलानि सरितः सर्वतः पूरयत च यथा पूर्वं शीघ्रं यात गच्छत च त्रयोदशस्य मन्त्रस्य पाठः उद्वऊर्मिः शम्या हन्त्वापो योक्त्राणि मुञ्चत मादुष्कृतौ वेनसाघ्न्यौ शूनमा रमतां त्रयोदशस्य मन्त्रस्य पदपाठः उत वः ऊर्मिः शम्याः हन्तु आपहयोक्त्राणि मुञ्चत मा अधुः कृतौ वि येन सा शूनं आ अरमतां त्रयोदशस्य मन्त्रस्य अन्वयः वह ऊर्मिः शम्या उत हन्तु आपहयोक्त्राणि मुञ्चत वेनसा अदुष्कृतौ अग्न्यौ शूनं मा आ अरमताम् त्रैगुण्यच्छस्य मंत्रस्य भावार्थः विश्वामित्रो नदीहि पुनराः हे नद्यः वह युष्माकं कल्लोलः तरंगः शम्याः युगकीला युग्मकंंठ पार्श्वादि संलग्ना रज्जवः उत ऊर्ध्वं यथा तथा हन्तु गच्छतु ऊर्ध्वं गच्छतु इत्याशयः तथा हे आपः आपः आपनोते हे इति निरुक्ते अभिमत फलानां आपयितर्यः शतपथ अस्ति अद्भिर्वा इदं सर्वमाप्तम् आपः जगन्निर्मात्र्यः मातृवत्पालयित्र्यः द्योतमानाः देव्यः इति महीधराचार्येण शुक्लयजुर्वेदस्य वाजसनेयसंहितायाः भाष्यक्रमे उक्तम् अस्ति हे देव्यः आपः यूयं योक्त्राणि ता रज्जूः मुञ्चत यथा न स्पृशन्ति तथा यान्तु इत्यभिप्रायः वेनसा विगतपापे अत एव अदुष्कृतौ अदुष्टकारिण्यौ कल्याणकर्मकारिण्यौ अघ्न्यौ अग्न्ये न केनापि तिरस्करणीये अहन्तव्ये शूनं समृद्धिं वृद्धिं मा आरमताम् आगच्छताम् ऋग्वेदे अनेकानि संवादसूक्तानि सन्ति तेषु इदं संवादसूक्तम् अन्यतमम् अस्ति अत्र विपाट श्रुतद्रियो प्रार्थना वर्तते अस्मिन् सूक्ते त्रयोदश मंत्राः सन्ति अस्मिन् सूक्ते द्वयोः स्थाने बहुवचनं पूजार्थम् अस्ति नमस्कारः